ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकम् 8 श्लोक 9। विबुध्य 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 च त्वं विबुध्य च त्वं विबुध्य च त्वं विबुध्य च त्वं जलगर्भशायिन् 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 जलगर्भशायिन्। विबुध्य च त्वं जलगर्भशायिन् विबुध्य च त्वं जलगर्भशायिन् विबुध्य च त्वं जलगर्भशायिन्। विलोक्य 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 लोकान् अखिलान् लोकान् अखिलान् लोकान् अखिलान् लोकान् अखिलान् लोकान् अखिलान् लोकान् अखिलान्। प्रलीनान् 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 विलोक्य लोकान् अखिलान् प्रलीनान् विलोक्य लोकान् अखिलान् प्रलीनान् विलोक्य लोकान् अखिलान् प्रलीनान्। विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान्। तेषु एव तेषु एव तेषु एव तेष्वेव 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 सूक्ष्म आत्मतया सूक्ष्म आत्मतया सूक्ष्म आत्मतया सूक्ष्मात्मतया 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 निजान्तः निजान्तः निजान्तः। तेष्वेव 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 सूक्ष्मात्मतया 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 निजान्तः निजान्तः निजान्तः। तेष्वेव सूक्ष्मात्मतया निजान्तः तेष्वेव सूक्ष्मात्मतया निजान्तः तेष्वेव सूक्ष्मात्मतया निजान्तः। स्थितेषु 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 विश्वेषु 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 स्थितेषु विश्वेषु स्थितेषु विश्वेषु स्थितेषु विश्वेषु ददाथ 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 दृष्टिं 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 ददाथ दृष्टिं ददाथ दृष्टिं ददाथ दृष्टिं। स्थितेषु विश्वेषु स्थितेषु विश्वेषु स्थितेषु विश्वेषु ददाथ दृष्टिं ददाथ दृष्टिं ददाथ दृष्टिं। स्थितेषु विश्वेषु ददाथ दृष्टिं स्थितेषु विश्वेषु ददाथ दृष्टिं स्थितेषु विश्वेषु ददाथ दृष्टिं। तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं। विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान्। तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं। विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं। विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं। विबुध्य च त्वं जलगर्भशायिन् त्रिलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं। विबुध्य च त्वं जलगर्भशायिन्
विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिम्।